अस्य श्रीलक्ष्मी नृसिंहसहस्रनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः लक्ष्मी नृसिंहो देवता श्रीलक्ष्मी नृसिंहः परमात्मेति बीजं लक्ष्मीर्मायेति शक्तिः जीवो बीजं बुद्धिः शक्तिः उदानवायुर्बीजं सरस्वती शक्तिः व्यञ्जनानि बीजानि स्वराः शक्तयः ॐ क्षां ऐं ह्रीं इति बीजानि क्लीं श्रीं आं आं इति शक्तयः विकीर्णनखदंष्ट्रायुधेति कीलकम् आकारा इति वेदकम् ॐ श्रीं हं क्षं